सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते भयव्यस्त्रायिनो देवी दुर्गे देवी नमोस्तुते सच्चिदानन्दरूपाय विश्वोत्पत्यादिहेतवे तापत्रय विनाशाय श्रीकृष्णाय वयं नमः यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानम् अधर्मस्य तदात्मानं सृजाम्यहं परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे गुरुर्ब्रह्मा गुरुर्विष्णु साक्षात् परब्रह्म गुरु साक्षात्
Parabrahma Tasmai Shri Gurave Namaha Tasmai Shri Gurave Namaha Tasmai Shri Tasmai Tasmai Shri Gurave Namaha Tasmai Shri Gurave Namaha Shri Ram Jaya Ram Jaya Jaya Ram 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 Raghupati Raghava Raja Ram Patita Pavan Sitaram Sita Ram Jaya Sita Ram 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 Shri Ram Jaya Ram Jaya Jaya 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 Ram Sitaram Bhavan ko jai Satya Sanatan Vaidhi Dharma ko jai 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 Shri Radhe Shyam Hari Hari Vasudevaya, Om Namo Bhagavate Vasudevaya, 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 Om Namo Bhagavate Vasudevaya, Yopaniramako, Sarasansararamako, Mopaniramako, Aideva Bhagavan, Aideva Bhagavan, Agyani Lai Gyanama, Aideva Bhagavan, Chanchalmayoman, Chanchalmayoman, Aideva Krishna Vrindavan, Chanchalmayoman, Vasudevaya, Vasudevaya, Om Namo Bhagavate Vasudevaya, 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 Om Namo Bhagavate Vasudevaya, Vasudeva Bhagavan ko jai. Hari Hari Om Namo Bhagavate Vasudevaya. Sachidananda rupaya viswatpatyati hetave tapatraya vinashaya shri krishnaya vayam namaha yam prabhadanta manupetam petakritim dvaipayano virahakatara juhava putreti tanmayataya tarago vine dustam sarvabhuta hridayam manimanatosmi Srimad Bhagavata Mahapurana Chaturtha Skandha Atha Ekavimsho Adhyaya Maitreya Vacha Maukti Kahi Kusumasragbhir Dukulai Swarna Toranai Mahasurabhidhi Mahasurabhivir Dhupair Manditam Tatra Tatra Vai Chandana Guru Toyardra Rathya Chatvara Margavata Pushpakshata Phalai Stokmair Lajai Irarchir Virarchitam Sabrindahi Kadali Stambhai
పూగపోతై పరిష్కృతం తరుపల్లవమాలాభిః సర్వతః సమలంకృతం ప్రజాస్తం దీపబలిభిః సంభృతా శేషమంగళై అభియుర్మృష్ట కన్యాశ్చ మృష్టకుండలమండితః శంఖదుందుభిఘోషేణ బ్రహ్మఘోషేణ చరత్విజాం వివేశభవనం వీరః స్తూయమానో గతస్మయః పూజితః పూజయామాస తత్ర తత్ర మహాయశః పౌరాంజానపదాం స్తాం స్తాం ప్రీతః ప్రియవరప్రదః స ఏవ మాదిన్య నవద్య చేష్టితః కర్మాణి భూయాంసి మహాన్ మహత్తమః కుర్వన్ ససాస వనిమండలం యశః స్ఫీతం నిధాయ రురుహే పరం పదం. సుత ఉవాచ తదాదిరాజశ్రీయశ్వ విజృంభితం గుణైరశైర్గుణవత్సభాజితం ఛత్తా మహాభాగవతః సదస్పతే కౌసారవిం ప్రాహ గిడంతమర్చయన్. విదుర ఉవాచ సోభిషిక్తః పృథుర్విభ్రైర్లబ్ధాశేషసురార్హణః బిభ్రత్స వైష్ణవం తేజో బాహోర్యాభ్యాం దుదోహగాం కో నశ్య కీర్తిం నశిడోత్యభిజ్ఞో యద్విక్రమోచ్ఛిష్టమశేష భూపః. లోకాః సపాలా ఉపజీవంతి కామ మద్యాపి తన్మే పదకర్మ శుద్ధం. మైత్రేయ వాచ గంగాయ మునయోర్నద్యో రంతరాక్షేత్రమా వసన్ ఆరవధాన్యమ బుభుజే భోగాన్ పుణ్యజిహాసయా సర్వత్రాస్ఖలితా దేశ సప్తద్వీపైకదండధృగ అన్యత్ర బ్రాహ్మణకులా దన్యత్రాచ్యుతగోత్రతః ఏకదాసీన్ మహాశత్ర దీక్షా తత్ర దివౌకశాం సమాజో బ్రహ్మర్షీణాం చ రాజర్షీణాం చ సతమ తస్మిన్ నరహత్సు సర్వేషు స్వచితేషు యథార్హతః ఉత్థితః సహసో ఉత్థితః సదసో మధ్యే తారాణా ముడురాడివ ప్రాంశు పీనాయత భుజో గౌర కంజారుణేక్షణ సునాశ సుముఖ సౌమ్య పీనాంస సుద్విజస్మిత వ్యూఢవక్షా బృహశ్రోణిర్ బలిబల్గుదలోదర ఆవర్తనాభిరోజస్వి కాంచనోరుదగ్రపాత్ సూక్ష్మవక్రాసిత స్నిగ్ధ మూర్ధజః కముకంధర మహాధనే దుకులాగ్రే పరిధాయోపవీయచ వ్యంజితాశేషగాత్రా వ్యంజితాశేషగాత్ర శ్రీర్నియమే న్యస్తభూషణ కృష్ణాజీనధర శ్రీమాన్ కుశపాణి కృతోచిత శిశిర స్నిగ్ధతారాక్ష సమైక్షత సమంతత ఊచివా నిదమూర్వీశ సదా సమర్షయన్నివ చారుచిత్రపదం శ్లష్ణం మృష్టం గూఢమవేక్లవం సర్వేషాముపకారార్థం తదా అనుబదన్నివ. రాజోవాచ సభ్యా శృణుత భద్రం వః సాధవోయ ఇహాగతః సత్సు జిజ్ఞాసుభిర్ధర్మ మా వేద్యం స్వమనీషితం అహం దండధర రాజా ప్రజానామిహయో జితః రక్షితా బ్రిజితః స్వేషు సేతుషు స్థాపితా పృథగ్ తస్మే తదనుష్ఠాన ధ్యానాహుర్బ్రహ్మవాదినః లోకాశిః కామసందోహ యస్య తుష్యతి దిష్టదృక్. యౌ ధరేర్కరం రాజా ప్రజాధర్మే స్వశిక్షయన్ ప్రజానాం సమలం భుంక్తే భోగం చ స్వం జహాతి సః తత్ప్రజా భర్తృపిండార్థం స్వార్థమేవా న శూయవః గురుతాధోక్షజ ధీయస్తర్హి మేనుగ్రహ కృతః యూయం తదనుమోదధ్వం పితృదేవర్షయోమలః కర్తుః సాస్తురనుజ్ఞాతు స్థూల్యం యత్ ప్రేత్య తత్ఫలం. అస్తి యజ్ఞపతిర్నామ కేషాంచిదర్హసత్తమః ఇహామూత్ర చ లక్ష్యంతే జ్యోత్స్నావత్యః క్వచిద్ భువః. మనోరుత్నపాదస్య ధ్రువస్యాపి మహీపతే ప్రియవ్రతస్య రాజర్షి రంగస్యాస్మత్ పితుః పితుః ఇదృశా నామ ధాన్యేశ మజస్య చ భవస్య చ ప్రహ్లాదస్య బలేశ్చాపి కృత్యమస్తి గదాభృతా దౌహిత్రాది నృతే మృత్యు శోచ్యాన్ ధర్మ విమోహితాన్ వర్గస్వర్గాపవర్గాణం ప్రాయేణైకాత్మ్యహేతునా యత్పాదసేవాభిరుచిస్తపస్వినా మశేష జన్మోపచితం మలం ధియః సద్యక్షిణోత్యన్వః మేధతి సతి యథా పదాంగుష్ట వినిహసితా సరిద వినిర్ధుతాశేష మనోమలః పుమా నసంగ విజ్ఞాన విశేష వీర్యవాన్ యదంఘ్రిమూలి కృతకేతనః పునర్నసంశ్రుతిం క్లేశవహం ప్రపద్యతే తమేవ యూయం భజతాత్మవృత్తిభిర్మనోవచః కాయగుణై స్వకర్మభిః అమాయినః కామదుగాంఘ్రిపంకజం యథాధికారావసితార్థసిద్ధయః అసా విహానేకగుణో గుణోధ్వరః పృథగ్విధ
द्रव्य गुण क्रियोक्ति भी विसंपद्य तीर्थ सलिंग नाम भीर विशुद्ध विज्ञान घन स्वरूपतः प्रधान कालाशय धर्म संग्रहे शरीर एष प्रतिपद्य चेतना क्रियाफलन्वयन विभुर्विभाव्यते यथा नलो दारुषु तद्गुणात्मकः अहो ममामि वितरन्त्यनुग्रहं हरिं गुरुं यज्ञ भुजा मधीश्वरम् स्वधर्म योगेन यजन्ति नामका स्वधर्म योगेन यजन्ति मामका निरन्तरं छोणितले दृढव्रतः मा जातु तेजः प्रभवेन्महरधिभि स्थितिक्षया तपसा विद्या च दे दिव्यमाने जित देवतानां कुले स्वयं राजकुलाद्विजानां ब्रह्मण देवः पुरुषः पुरातनो नित्यं हरिर्यचरणाभिवन्दनाद् अवाप लक्ष्मी मन पायिनीं यशो जगत् पवित्रं च महत्तमाग्रणी यत्सेवया शेष गुहाशयः स्वराड् विप्रप्रियस्तु स्यति काममीश्वरः तदेव तद्धर्मपरैर्विनीतैः सर्वात्मना ब्रह्मकुलं निषेव्यतां पुमान् लभेता नति वेलमात्मनः प्रसीदतो होत्यन्तसमं स्वतः स्वयं यन्नित्यसम्बन्ध निषेवया ततः परं किमत्रास्ति मुखं हरिविहविर्भुजाम् अस्नात्यनन्तः खलु तत्त्वको विदेहि श्रद्धाहुतं यन्मुख ईज्यनामभिः न वै तथा चेतनया बहिष्कृते उतासने पारमहंस्य पर्यगोः यद्ब्रह्म नित्यं विरजं सनातनं श्रद्धा तपो मङ्गलमौन संयमैः समाधिना बिभ्रति हार्थदृष्टये यत्रेदमादर्श इवा बभाषते तेषामहं पाद सरोजरेणु मार्या बहेया धिकिरीटमायोः यं नित्यदा विव्रतासु पापं न सत्यमं सर्वगुणा भजन्ति गुणायनं शीलधनं कृतज्ञं वृद्धाश्रयं संवृण तेनु सम्पदः प्रसीदतां ब्रह्मकुलं गवां च जनार्दनः सानुचरश्च मह्यम्। मैत्रेय उवाच इति ब्रुवाणुं नृपतिं पितृदेव द्विजातयः तुष्टुभिर्हृष्टमनसः साधुवादेन साधवः पुत्रेण जयते लोका नीतिसत्यवती श्रुतिः ब्रह्मदण्डः हतः पापो यद्वेनोत्यतरतमः हिरण्यकशिपुश्चापि भगवन्निन्दया तमः विवीक्षुरत्यगात् सूनो प्रह्लादस्यानुभावतः वीरवर्यपितः पृथिव्याः समः सञ्जीव शाश्वतिः यस्य दृश्यच्युते भक्तिः सर्वलोकैकभर्तरी अहो वयं ह्यद्य पवित्रकीर्ते अहो वयं ह्यद्य पवित्रकीर्ते त्वयैव नाथेन मुकुन्दनाथः य उत्तमश्लोकतमस्य विष्णोर्ब्रह्मण्यदेवस्य कथां व्यनक्ति नात्यद्भुतमिदं नाथ तवाजीव्यानुशासनं प्रजानुरागो महतां प्रकृतिः करुणात्मनाम् अद्य नस्तमसः पार स्त्वयोपासादितः प्रभो भ्राम्यतां नष्टदृष्टीनां कर्मभिर्दैवसङ्गितैः नमो विवृद्धसत्त्वाय पुरुषाय महीयसे यो ब्रह्म क्षत्रमा विश्य विभर्तीदं स्वतेजसा। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुष्कन्धे एकविंशोऽध्यायः श्रीहरये नमः। भक्तिसुतौ तौ तरुणौ गृहीत्वा प्रेमहि करोपासहसा विरासीत् श्रीकृष्णगोविन्द हरे मुरारे नाथे तिनामानि मुहुर्वदन्ति। अथ द्वाविंशोऽध्यायः मैत्रेय उवाच जनेषु प्रगणात् स्वयं पृथुं पृथुलविक्रमं तत्रोपजग्मुर्मुनयश्चत्वारः सूर्यवर्चसः तांस्तु सिद्धेश्वरान् राजा व्योम्नोपतरतोर्चिषा लोकान् पापान् कुर्वत्या सानुगोचष्टलक्षितान् तदर्शनोद्गतान् प्राणान् प्रत्यधित् सूरिवोत्थितः सदस्यानुगो वैन्य इन्द्रियेषु गुणानिव गौरवाद्यन्त्रितः सभ्य प्रश्रयान्नत कन्धरः विधिवत् पूजयाञ्चक्रे गृहीताघ्यरहणासनान् तत्पादशौचशल्यैर्मार्जितालकबन्धनः तत्र शीलवतामृत माचरन् मानयन्निव हाटकासन आसीनान् स्वधिष्णे शिवपावकान् सदा संयमसंयुक्तः प्रीतः प्राह भवाग्रजान्। पितुरुवाच अहो आचरितं किं मे मङ्गलं मङ्गलायनः यस्य भो दर्शनं ह्यासीत् दुर्दर्शानां च योगिभिः किं तस्य दुर्लभतर मिह लोके परत्र च यस्य विप्राः प्रसीदन्ति शिवो विष्णुश्च सानुगः नैव लक्षयते लोको लोकान् पर्यटतोऽपि यान् यथा सर्वदृशं सर्व आत्मानं येष हेतवः अधना अपि ते धन्यः साधवो गृहमेधिनः यद्गृहा ह्यर्ह्य
यद्गृह यर्हवर्याम्बु तृणभूमीश्वरावरः व्यालालय द्रुमा वैते व्यरिक्ताखिल सम्पदः यद्गृहास्तीर्थ पादीय पादतीर्थ विवर्जितः स्वागतम्भो द्विजा श्रेष्ठा यद्व्रतानि मुमुक्षवः चरन्ति सदया धीरा बाला एव बृहन्ति च कचिन्नः कुशलं नाथ इन्द्रियार्थार्थ भेदिनां व्यसना वापयेतस्मिन् पतितानां स्वकर्मभिः भवत्सु कुशल प्रश्न आत्मा रामेषु नेष्यते कुशला कुशला यत्र न सन्ति मतिवृत्तयः तदहं कृतविश्रम्भ सुहृदो वस्त पश्विनां सम्पृच्छे भवये तस्मिन् क्षेमः केनाञ्जसा भवेत् व्यक्तमात्मवतामात्मा भगवान् आत्मभावनः स्वानामनुग्रहाय मां सिद्धरूपी चर त्यजः मैत्रेय उवाच पृथोस्तत्सूक्तमा करण्य सारं सुष्ठुमितं मधु स्मयमान इव प्रीत्या कुमारः प्रत्युवाच सनत्कुमार उवाच साधु पृष्ठं महाराज सर्वभूतहितात्मना भवता विदुषा चापि साधूनां मतिरीदृशी सङ्गमः खलु साधूना मुभयेषां च सम्मतः यत्सम्भाषणसम्प्रश्नः सर्वेषां वितनोति सम् अस्त्येव राजन् भवतो मधुद्विषः पादारविन्दस्य गुणानुवादने रतिर्दुरापा विधुनोति नैष्ठिकी कामं कषायं मलमन्तरात्मनः शास्त्रेषु यानेव सुनिश्चितो नृणां क्षेमस्य मध्यग् विमृशेषु हेतुः असङ्ग आत्मव्यतिरिक्त आत्मनि असङ्ग आत्मव्यतिरिक्त आत्मनि दृढा रतिर्ब्रह्मणि निर्गुणे चया शास्त्रधया भगवद्धर्मचर्यया जिज्ञासया आध्यात्मिकयोगनिष्ठया योगेश्वरोपासनया च नित्यं पुण्यश्रवः कथया पुण्यया च अर्थेन्द्रिया रामसगोष्ठ्यतृष्णया तत्सम्मताना मम परिग्रहेण च विविक्तरुच्या परितोष आत्मन् विना हरेर्गुणपीयूष पानाद् अहिंसया पारमहंस्य चर्यया स्मृत्या मुकुन्दा चरिताग्रेशीधुना यमैरकामैर्नियमैश्चाप्यनिन्दया निरीहया द्वन्द्वतितिक्षया च हरेर्मुहुस्तत्परकर्णपुर गुणाभिधानेन विजृम्भमाणया भक्त्या ह्यसङ्गः सदसत्यनात्मनि स्यान्निर्गुणे ब्रह्मणि चाञ्जसा रतिः यदा रतिर्ब्रह्मणि नैष्ठिकी पुमा नाचार्यवान् ज्ञानविराग रमहसा दहत्यवीर्यं हृदयं जीवकोशं पञ्चात्मकं योनि मिबोत्थितोऽग्निः दग्धाशयो मुक्त समस्त तद्गुणो नैवात्मनो बहिरन्तर्विचष्टे परात्मनोर्यद् व्यवधानं पुरस्तात् स्वप्ने यथा पुरुषस्तद्विनाशे आत्मानमिन्द्रियार्थं च परं यदुभयोरपि सत्याशय उपाधौ वै पुमान् पश्यति नान्यदा निमित्ते सति सर्वत्र जलादावपि पुरुषः आत्मनश्च परस्यापि भिधां पश्यति नान्यदा इन्द्रियैर्विषयाकृष्टे राक्षिप्तं ध्यायतां मनः चेतनां हरते बुद्धे स्तम्भस्तोयमिवद्हरदात् भ्रास्यत्यनु स्मृतिश्चित्तं ज्ञानभ्रंशः स्मृतिक्षये तद्रोधं कवयः प्राहु रात्मापन्नवमात्मनः नाथः परतरो लोके पुंसः स्वार्थव्यतिक्रमः यदध्यन्यस्य प्रेयदस्त्व मात्मनः स्वव्यतिक्रमाद् अर्थेन्द्रियार्थभिध्यानं सर्वार्थापन्नवो नृणां भ्रंसितो ज्ञानविज्ञानदेनाविशति मुख्यतां न कुर्यात् कञ्चित् सङ्गं तमस्तीव्रं तितीरिषोः धर्मार्थकामोक्षाणां यदत्यन्तविघातकं तत्रापि मोक्ष एवार्थ आत्यन्तिकतयेष्यते त्रैवर्ग्योऽर्थो यतो नित्यं कृतान्तभयसंयुतः परे वरे च ये भावा गुणव्यतिकरादनु न तेषां विदिते क्षेम मीषविध्वंसिताशिषां त्वत्वं नरेन्द्र जगता मथतस्थुषां च देहेन्द्रियाशुधिषणात्मभिरावृतानां या क्षेत्रवित्तपतया हृदि विश्वगाभिः प्रत्यक्षका अस्ति भगवान् स्तव स्तमवेही सोऽस्मि यस्मिन्निदं सदसदात्मतया विभाति माया विवेकविधुतिः स्रजि बाहि बुद्धिः त्वं नित्यमुक्तपरिशुद्धविबुद्धतत्त्वं प्रत्यूढकर्मकलिल प्रकृतिं प्रपदे
यत्पाद पंकज यत्पाद पंकज पलाश विलास भक्त्या कर्माशयम् ग्रथित मुद्ग्रथयन्ति सन्तः तद्वन्तरिक्तमतयो यत योऽपि विरुद्ध श्रोतो गणास्तमरणं भज वासुदेवं कृष्णो महान् य भवार्णव माल कृष्णो महान् य भवार्णव म प्लवेशां सर्वर्गनक्रम सुखेन तितिरसन्ति तत्त्वं हरिर्भगवतो भजनीयमङ्घ्रिं कृत्वोडुपं व्यसनमुत्तर दुस्तरहारणं मैत्र उवाच स एवं ब्रह्मपुत्रेण कुमारेणात्मेधसा दर्शितात्मगतिः सम्यक् प्रशस्योवाच तं नृपः राजोवाच कृतो मेऽनुग्रहः पूर्वं हरिणार्तानुकम्पिना तमापादयितुं ब्रह्मन् भगवन् यूयमागतः निष्पादितश्च कास्नेन भगवद्भिर्घृणालुभिः साधूच्छिष्टं हि मे सर्वमात्मना सह किं ददे प्राणाधारः सुता ब्रह्मन् गृहाश्च सपरिच्छदः राज्यं बलं महि कोश इति सर्वं निवेदितम् सैनापत्यं च राज्यं च दण्डनेतृत्वमेव च सर्वलोकाधिपत्यं च वेदशास्त्र विदर्हति स्वमेव ब्राह्मणो भुङ्क्ते स्वं वस्ते स्वं ददाति च तस्यैवानुग्रहेणान्नं भुञ्जते क्षत्रियादयः यैरीदृशी भगवतो गतिरात्मवादे एकान्ततो निगमिभिः प्रतिपादितानः तुष्यन्त्वदभ्रकरुणः स्वकृतेन नित्यं को नाम तत्प्रतिकरोति विनोदपात्रं मैत्रेय उवाच त्वात्मयोगपतय आदिराजे न पूजिताः शीलं दधि तदीयं संसन्तः खे भूवन्मिषतां नृणां वन्यस्तु धुर्यो महतां संस्थित्याध्यात्मशिक्षया आप्तकाममिवात्मानं मेन आत्मन्यवस्थितः कर्माणि च यथा कालं यथा देशं यथा बलं यथोचितं यथा वित्त मकरोत् ब्रह्म सात्कृतं फलं ब्रह्मणि विन्यस्य निर्विसङ्गः समाहितः कर्माध्यक्षं च मन्वान् आत्मानं प्रकृतेः परं गृहेषु वर्तमानोऽपि ससाम्राज्यश्रियान्वितः नासज्जतेन्द्रियार्थेषु निरहम्मतिरर्कवत् एव मध्यात्मयोगेन कर्माण्यनुसमाचरन् पुत्रानुत्पादयामास पञ्चार्चिष्यात्मसम्मतान् विजितास्वं धूम्रकेशं हर्यस्वं द्रविणं मृगं सर्वेषां लोकपालानां दधारैकः पृथुर्गुणान् गोपिथाय जगत्सृष्टेः काले स्वे स्वे च्युतात्मकः मनोवाग्वृत्तिभिः सौम्यैर्गुणैः संरञ्जयन् प्रजाः राजेत्यधान्नामधेयं सोमराज इवापरः सूर्यवद् विसृजन् गृणन् प्रतपं स भुवो वशो दुर्धर्षस्तेजसेवाग्निर्महेन्द्र इव दुर्जयः तितिक्षया धरित्रीव देवरीवाभीष्ट नृणां वर्षति स्म यथा कामं पर्जन्य इव तर्पयन् समुद्र इव दुर्बोध सत्येनाचलराडिव धर्मराडिव शिक्षाय माश्चर्ये हिमवानिव कुबेर इव कोषाढ्यो गुप्तार्थो वरुणो यथा मातरिष्वेव सर्वात्मा बलेन सशौजसा अभिसह्यतया देवो भगवान् भूतराडिव कन्दर्प इव सौन्दर्ये मनस्वी मृगराडिव वात्सल्ये मनुबन्नृणां प्रभुत्वे भगवान् यः बृहस्पतिर्ब्रह्मवादे आत्मवद्वे स्वयं हरि भक्त्या गोगुरुविप्रेषु विश्वक्षेनानुवर्तिषु ह्रिया प्रश्रयशीलाभ्यमात्मतुल्यः परोद्यमे कीर्त्योर्ध्वगीतया पुंस्त्रैलोके तत्र तत्र प्रविष्टः कर्णरन्ध्रेषु स्त्रीणां रामः सतामिव इति श्रीमदात्मापुराणी पारमहंस्यं संहितायां चतुष्कन्धे पृथ्वीचरिते द्वाविंशोऽध्यायः श्रीहरये नमः भक्ति शुद्धावतौ तरुणौ गृहीत्वा प्रेमैकरूपा सहसा विरासीत् श्रीकृष्णगोविन्द हरे मुरारे नाथेति नामानि मुहुर्वदन्ति गोविंद गोविंद हरे मुरारे गोविंद गोविंद मुकुंद कृष्ण गोविंद गोविंद रथांग पाणे गोविंद दामोदर माधवेति य प्राकृतिर्ज्ञान पथैर्जनानां यथा स्वयं देहगतो विभाति यथा नीलपार्थिवमाश्रितो गुणं स ईश्वरो मे कुरुतां मनोरथं मंगलं भगवान् विष्णु मंगलं गरुड़ध्वज मंगलं पुनरेकाक्ष मंगलायतनो हरि वन्दे देवमुमापतिं सुरगुरुं वन्दे जगत्कारणं वन्दे पन्नगभूषणं मृगधरं वन्दे पशूनां पतिं वन्दे सूर्यशशाङ्कं वन्दिनयनं वन्दे मुकुन्दप्रियं वन्दे भक्तजनाश्रयं च वरदं वन्दे शिवं शङ्करम् हरि हरि अब यो 21 र 22 अध्यायको कथासारलाई भागवत कुञ्जबाट प्रस्तुत गरिँदैछ।
मैत्रेय भन्दछन् एक्काइसौँ अध्याय उठी प्रजाको बीच सभामा दिन्छन् भाषण पृथु नृपति हे मेरा प्रिय प्राण प्रजा हो भन्दछु सुन सब कान दिई जो राजा कर मात्र लिएर दिँदैन निशिक्षा धर्मप्रति पाप प्रजाको भोगी त्यसले नास्तछ सब ऐश्वर्य पछि नित्य लगाओ हरिमा चित्त कीर्तन त्यसकै नित्य गर ब्राह्मण हरिजन गाईलाई हरि सम्झी सम्मान गर सुनेर यो उपदेश प्रजाहरू टेकी शिरले भूमि प्रदेश भन्छन् तिम्रो जय हो धन्य छ हरि सम्झायो आज नरे हरि हरि मैत्रेय भन्दछन् बाइसौँ अध्याय चतुसन आए पृथुका घरमा स्वच्छन् पृथु सम्मान गरी श्रेय कसोरी होला हाम्रो भन्छन् चतुसन दया गरी भन्छन् चतुसन दया गरी चतुसन आए पृथुका घरमा स्वच्छन् पृथु सम्मान गरी श्रेय कसरी होला हाम्रो भन्छन् चतुसन दया गरी भन्छन् चतुसन दया गरी विषय वासना छुटेर हरिको भक्ति हुनु हो श्रेष्ठ अति जसद्वारा यी पञ्चकोशहरू डढ्छन् अनि देखिन्छ पति जति चाँडो हरि भक्तिद्वारा मनको चुरो मर्छ सबै त्यति चाँडो अरू योग यागले मन निर्मल बन्न मन निर्मल बन्दैन कवै त्यसकारण अब वासुदेवको गर कीर्तन अलमस्त भई पारी ढुङ्गा त्यसकै पाऊ भवसागर तर खुसी भई पदमा राखी शिर पृथु भन्छन् यसको बदला दिउँ म के प्राणपुत्र गृह राज्य के कोष भू गरी समर्पण किन्तु रिसे सर्वलोकको शासन सेनापतित्वको अधिकारी प्रभु हुन् वेद अनुग्रह हुनकै बाट पाउँछन् भोग्नहरू ज्ञान दान जो दिनुभयो त्यसको बदला हुनु हो स्वयं खुसी दिउँ भने पनि आफ्नै हुन्छ हँसी उडाउनु विश्वप्रति हँसी उडाउनु विश्वप्रति भज गोविन्दम भज गोविन्दम गोविन्दम भज मूढमते गेयम गीता नाम सहस्रम ध्येयम श्रीपति रूपम जस्रम नेयम सज्जन संगे चित्तम देयम दीन जनाच वितम भज गोविन्दम गोविन्दम भज मूढमते भज गोविन्दम भज गोविन्दम गोविन्दम भज मूढमते ज्ञेयं गीता नाम सहस्रं ध्येयं श्रीपति रूपं जस्रं नेयं सज्जन संगे चित्तं देयं दीन जनाय च वित्तम् भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते हरे राम हरे राम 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 हरे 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 कृष्ण हरे कृष्ण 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 हरे हरे राधे श्याम राधे श्याम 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 राधे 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 कृष्ण राधे कृष्ण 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 राधे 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 कृष्ण राधे कृष्ण कृष्ण कृष्ण